घृतापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां बलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। रसगंगाधरस्य प्रथमानने काव्यभेदाः विचारिताः सन्ति। अत्र काव्यभेदाधिकरणे उत्तमोत्तम काव्यम्, उत्तम काव्यम्, मध्यम काव्यम्, अधम अधम काव्यम् चेति चत्वारः काव्यस्य भेदाः प्रतिपादिताः। तत्र उत्तमोत्तम काव्यस्य उत्तम काव्यस्य विषये च पूर्वं विचारः जातः। अद्य अग्रिमः ग्रन्थः वर्तते मध्यम काव्यस्य। पंडितराज मते तदेव मध्यमं काव्यम उच्यते यन्मम्मटादिभिः अर्थचित्रं कथितम्। अस्मिन् पंडितराजानुसारेण मध्यमे काव्ये व्यंग्य चमत्कारापेक्षया वाच्य चमत्कारः प्रधानं भवति। यस्मिन् काव्ये व्यंग्यार्थस्यापि चमत्कारः भवति, व्यंग्यार्थः अपि चमत्कारी भवति, एवं वाच्यार्थः अपि चमत्कारी भवति। किन्तु व्यंग्यजन्यः चमत्कारः वाच्यजन्य चमत्कारापेक्षया अपकृष्टः भवति। सर्वत्र काव्ये अर्थोपि चमत्कारजनकः, शब्दोपि च चमत्कारजनकः भवति। किन्तु अत्र मध्यमे काव्ये व्यंग्य चमत्कारः वाच्य चमत्कारापेक्षया अपकृष्टः भवति। एवं वक्तुं शक्यते यत् व्यंग्य चमत्कारापेक्षया वाच्य चमत्कारः यत्र उत्कृष्टः भवति तन्मध्यमं काव्यं भवति। एवं च यस्मिन् काव्ये शब्दजन्यः चमत्कारः अर्थजन्य चमत्कारापेक्षया प्रधानं भवति
तत्र अधमं काव्यं भवति। इत्थम् अद्य मध्यमं काव्यम् अधमं काव्यं च रसगंगाधरानुसारेण अत्र विचारणीयं वर्तते। तत्र मध्यम काव्यस्य लक्षणम् एवं विद्यते। यत्र व्यंग्य चमत्कारा समानाधिकरणः वाच्य चमत्कारः तत् तृतीयम्। तत् काव्यं तृतीयम् उच्यते। यत्र वाच्यजन्यः वाच्यार्थज्ञानजन्यः चमत्कारः आनन्दविशेषः व्यङ्ग्यचमत्कारस्य व्यङ्ग्यजन्यस्य चमत्कारस्य असमानाधिकरणः भवति, समानाधिकरणः न भवति। ययोः पदार्थयोः अधिकरणम् अर्थात् आधारः समानं भवति, एकं भवति। तौ पदार्थौ समानाधिकरणौ उच्यते। यथा एकस्यामेव चतुष्पादिकायां खट्वायां वा उपविष्टौ द्वौ पुरुषौ यदा भवतः एकः रामः अपरः श्यामः, तो द्वयोः रामश्यामयोः अधिकरणं खट्वा चतुष्पादिका वा वर्तते। खट्वा रूपं चतुष्पादिका रूपं वा अधिकरणम् एकमेव अस्ति। अतः तत्र वक्तुं शक्यते राम समानाधिकरणः श्यामः अस्ति, एवं श्याम समानाधिकरणः रामः वर्तते। एकस्मिन् आधारे स्थितयोः समानाधिकरण्यं भवति। यौ समानाधिकरणौ पदार्थौ तौ सह तिष्ठतः। यौ सह न तिष्ठतः तौ असमानाधिकरणौ उच्यते। यथा रामः चतुष्पादिकायां श्यामश्च भूमौ उपविष्टः, तदा एकाधिकरणत्वेन तयोः सहवासः
नास्ति। तो असमानाधिकरणः इत्यस्य अर्थः वर्तते असहवासी। व्यंग्य चमत्कारस्य असमानाधिकरणः असहवासी वाच्य चमत्कारः यत्र काव्ये भवति तत् तृतीयम्। अतएव स्वनामधन्येन भट्टमथुरा नाथ शास्त्रिणा रसगंगाधरस्य सरलायां कथितं व्यंग्य चमत्कारस्य असमानाधिकरणः असहवासी व्यंग्य असहवासी इति अर्थः वर्तते व्यंग्य चमत्कारा समानाधिकरणः। यत्र व्यंग्य चमत्कारेण सह तुल्यकक्षतया वाच्य चमत्कारः न भवति, समान रूपेण वाच्य चमत्कारः न भवति इति अक्षरार्थः लभ्यते। केवलः शब्दार्थः एव अत्र गृह्यते तर्हि अत्र प्रश्नः भवति यत् असामानाधिकरण्यम् सामानाधिकरण्यम् वा उत्कृष्टयोः अपकृष्टयोः कदाचित् तु उत्कृष्टापकृष्टयोः अपि भवितुम् अर्हति। अतः व्यंग्य चमत्कारेण सह यत्र वाच्य चमत्कारः न तिष्ठति इत्यर्थ करणेन एवं न ज्ञातुं शक्यते यत् व्यंग्य चमत्कारः प्रधानम् अस्ति अथवा वाच्य चमत्कारः प्रधानम् अस्ति। असमानाधिकरणयोः पदार्थयोः कः उत्कृष्टः कः अपकृष्टः इति न ज्ञातुं शक्यते यावत् विशिष्य केनचित् शब्देन न प्रतिपाद्यते। यथा रामकृष्णौ समानाधिकरणौ तर्हि तयोः कः उत्कृष्टः कः अपकृष्टः अथवा रामश्यामौ असमानाधिकरणौ तर्हि अत्रापि प्रश्नः अनयोः कः उत्कृष्टः कश्च अपकृष्टः। अतः व्यंग्य चमत्कारः उत्कृष्टः भवति अथवा वाच्य चमत्कारः अत्र उत्कृष्टः भवति इति संशयः उदेति, प्रश्नः भवति। अस्य समाधानं
प्रसंगानुसारेण भावग्रहणेन च कर्तुं शक्यते। प्रायेण लोके उत्कृष्टापकृष्टयोः सहवासः औचित्येन न भवति। एकस्य उत्कृष्टस्य अपरस्य अपकृष्टस्य च एकस्मिन्नेव अधिकरणे विद्यमानता लोकदृशा समुचिता नास्ति। व्यधिकरणत्वं भिन्नाधिकरणत्वं प्रायेण दृश्यते। दुर्जन सज्जनयोः विद्वान् मूर्खयोः सामानाधिकरण्यं प्रशस्तं न स्वीक्रियते। अतः असमानाधिकरण्यं तत्र भवति। अत्र प्रकरणानुसारेण विवक्षितं वर्तते कि व्यंग्य चमत्कारः अत्र अपकृष्टः भवति। वाच्य चमत्कारश्च तदपेक्षया उत्कृष्टः भवति। एवं वाच्य चमत्कारे व्यंग्य चमत्कारा समानाधिकरण्यं यत् वर्तते तत् उत्कृष्टत्वेन अस्ति। वाच्य चमत्कारः व्यंग्य चमत्कारापेक्षया अत्र उत्कृष्टः, तदपेक्षया व्यंग्य चमत्कारः अपकृष्टः। यतो हि अत्र व्यंग्यार्थः स्फुटः न भवति, अस्फुटः भवति। अतएव रसचंद्रिकायाम् उक्तं वर्तते व्यंग्य चमत्कारा सामानाधिकरण्यं नाम वाच्य चमत्कृतिम् अपेक्ष्य अस्फुटत्वादिना व्यंग्य चमत्कारस्य अपकर्षः। व्यंग्य चमत्कारस्य यस्मात् कारणात् अपकर्षः वर्तते, व्यंग्य चमत्कारः अपकृष्टः भवति, तस्मात् वाच्य चमत्कारेण सह अस्य समानाधिकरण्यं न भवति। इत्थम् अत्र वक्तुं शक्यते यस्मिन् काव्ये व्यंग्यजन्यः चमत्कारः यह भवति तदपेक्षया वाच्य चमत्कारः प्रधानम् उत्कृष्टः वा भवति, तत् काव्यं मध्यमम् उच्यते। व्यंग्यार्थापेक्षया अत्र वाच्यार्थे एव चमत्कारजनकता भवति। व्यंग्यार्थ ज्ञानेन सहृदयाः तथा आनन्दं न अनुभवन्ति यथा वाच्यार्थ ज्ञानेन। चमत्कारित्वं तु उभयत्र अस्ति, वाच्ये व्यंग्ये च, किन्तु व्यंग्ये चमत्कारिता या वर्तते, चमत्कारजनकता या वर्तते, सा व्यंग्यनिष्ठ चमत्कारजनकतापेक्षया उत्कृष्टा अस्ति। वाच्यार्थः उत्कृष्टः तत्र भवति व्यंग्यार्थापेक्षया।
तत्र उदाहरणं दत्तं यथा यमुना वर्णने तनय मैनाक गवेषण लंबीकृत जलनिधि जठर प्रविष्ट हिमगिरि भुजायमानायाः भगवत्याः भागीरथ्याः सखी। अत्र यमुना वर्णनम यत् पंडितराजस्य प्रबंध विशेषः अस्ति, तत्र यमुना वर्णने यमुना नदी भगवत्याः भागीरथ्याः गंगायाः सखी कथिता। यमुना भगवत्याः भागीरथ्याः गंगायाः सखी वर्तते। कीदृश्याः भागीरथ्याः, भागीरथी गंगा कीदृशी अस्ति? तो प्रसिद्धं वर्तते यत् गंगा हिमालयात् प्रवहमाना समुद्रं प्रविशति, तर्हि समुद्रस्य सलिले अन्तः गंगा नदी प्रविशति, समुद्र मध्ये प्रविशति। गंगा स्वच्छा निर्मला वर्तते। सा गंगा उत्प्रेक्ष्यते यत्र यत् गंगा हिमालयस्य भुजः अस्ति, हस्तः। गंगा हिमालयस्य भुज इव वर्तते। कः भुजः? तत्र दीयते विशेषणं जलधि जठर प्रविष्टः। जलधेः समुद्रस्य जठरे गर्भे प्रविष्टः यः वर्तते, प्रविष्टः यह वर्तते हिमगिरि भुजः। हिमगिरेः भुजः तद्वत् आचरन्ती वर्तते भगवती भागीरथी तस्या सखी। यमुना अस्ति। हिमालयः, हिमालयस्य भुजः जलधि जठरे किमर्थं प्रविष्टः? तर्हि उच्यते पुराणानुसारेण हिमालय पर्वतस्य मेरुः मैनाकश्च पुत्रो वस्तः। मैनाक पर्वतस्य पक्षः इंद्रेण न छिन्न। अन्ये ये पर्वताः आसन् तेषां पक्षाः छिन्नाः। श्रूयते यत् पूर्वं पर्वताः पक्षवन्तः आसन्, अतः उत्पतन्तः यत्र कुत्रापि गच्छन्ति शिलादि वर्षां कुर्वन्ति स्म। एवं विनाशस्य कारणानि आसन्, अतः इन्द्रेण स्ववज्रेण पर्वतानां पक्षाः छिन्ना। ततः मैनाकः अपि भीतः ममापि पक्षः इन्द्रेण छेत्स्यते इति, अतः समुद्रे स निलीनः। तर्हि हिमालयः विचारयति मम पुत्रः मैनाकः
समुद्र मध्ये निलीनः अस्ति, अतः स्वभुजेन तं स्वपुत्रं गवेषयामि अन्विष्यामि। अतः उक्तं तनयः यः वर्तते, पुत्रः यः वर्तते मैनाकः, हिमालयस्य यः पुत्रः मैनाकः, पुत्रः तनयः यः मैनाकः, तस्य गवेषणाय समुद्र मध्ये अन्वेषणाय, कस्यचित् पुत्रः यदि समुद्रे निमग्नः तर्हि यथाशक्ति स स्वपुत्रस्य समुद्रात् निष्कासनाय अथवा जलस्थानात् निष्कासनाय विविधान् उपायान् स करोति। अतः हिमालयः वर्तते पिता, तस्य पुत्रः समुद्रे मग्नः, अतः हिमालयः स्वस्थाने स्थितः एव गंगा रूपेण भुजेन समुद्रे पतितं प्रच्छन्नम् अन्विष्यति। तो तनयः यः मैनाकः वर्तते तस्य गवेषणाय लंबीकृतः, दीर्घीकृतः। लोकेऽपि दृश्यते किंचित् वस्तु यदि जले पतितं भवति तर्हि तस्य निष्कासनाय हस्तः दीर्घः क्रियते। यदि तादृशः हस्तः दीर्घः भवति, यावत् जलतले प्रविशति अतः दीर्घः क्रियते। तो लंबीकृतः तनय मैनाकस्य गवेषणाय लंबीकृतः दीर्घीकृतः जलधि जठरे समुद्र मध्ये प्रविष्टश्च यः वर्तते हिमगिरि भुजः। तद्वत् यह या आचरति, तो भुजः इव या आचरति सा भुजायते। गंगा या वर्तते सा हिमगिरेः भुज इव आचरति। हिमगिरिः स्वच्छः पर्वतः, निर्मलः पर्वतः, अतः तस्य भुजः अपि निर्मलः एव भवेत्, स्वच्छः भवेत्, धवलः भवेत्। भगवती भागीरथी अपि धवला वर्तते, अतः सा भागीरथी हिमगिरेः भुज इव आचरति। अत्र उपमानवाचकात् भुज शब्दात् कर्तुः क्यं सलोपश्च इति सूत्रेण क्यं प्रत्ययः अस्ति। यथा भवति चंद्र इव आचरति, तो चंद्रायते। तथा भुज इव आचरति इति भुजायते, तो भुजाय इति धातुः अस्ति, क्यं प्रत्ययः वर्तते। ङित् धातुः अस्ति, अनुदात ङित् आत्मनेपदम् इति आत्मनेपदं भवति। अत्र आत्मनेपदिनः ये धातवः ततः शत्री शता न भवति, शत्री प्रत्ययः न भवति। शानच् प्रत्ययः, अतः शानच् प्रत्ययः अस्ति भुजायमाना, चंद्रायमानः तथैव भुजायमानः। भागीरथ्याः विशेषणम्, अतः स्त्रीलिंगे प्रयोगः वर्तते। तो तनयस्य मैनाकस्य गवेषणाय दीर्घीकृतः समुद्र मध्ये प्रविष्टः यः हिमालयस्य भुजः वर्तते, तद्वत्
आचरन्त्याः भगवत्याः भागीरथ्याः सखी यमुना वर्तते। या भगवती भागीरथी हिमगिरेः भुज इव अस्ति सा या सा भागीरथी तस्याः सखी यमुना वर्तते। अत्र भगवत्यां भागीरथ्यां हिमगिरी भुजायमानत्वम् उत्प्रेक्षितम्। हिमगिरी भुज हिमगिरी भुजः यः वर्तते तस्य उत्प्रेक्षा कृता वर्तते संभावना। किम एषा भगवती भागीरथी तनय मैनाक गवेषण लंबीकृत जलधि जठर प्रविष्ट हिमगिरी भुजाय हिमगिरी भुजः वर्तते। तनय मैनाक गवेषण लंबीकृत जलधि जठर प्रविष्ट हिमगिरी भुजः किम एषा अस्ति मन्ये हिमगिरी भुजः एषा वर्तते। अतः हिमगिरी भुजत्वम् अत्र संभावितम्। यतो हि भगवत्यां भागीरथ्यां हिमगिरी भुजस्य सादृश्यं कविना अत्र कल्पितम् अस्ति। लोके प्रसिद्धं नास्ति, शास्त्रेपि प्रसिद्धं क्वचित् नास्ति यत् भागीरथी हिमगिरेः भुजः वर्तते। यत्र उपमानं लोकशास्त्रा प्रसिद्धं भवति तत्र उपमालंकारः स्वीकर्तुं न शक्यते। तत्र उत्प्रेक्षा अलंकारः मन्यते। अतः हिमगिरी भुजत्वं भगवत्यां भागीरथ्याम् अत्र उत्प्रेक्षितम् अस्ति। अतः उत्प्रेक्षालंकारः अस्ति। उत्प्रेक्षा वर्तते संभावना। संभावना अस्ति उत्कटकोटिकः संशयः। यथा कश्चित् रज्जौ संशयं कुर्यात् अयं पदार्थः रज्जुः अस्ति अथवा नहीं अयम सर्पः एव वर्तते तो सर्पत्व रूपा कोटिः यदा उत्कटतया प्रतीयते तदा उत्प्रेक्षा तत्र उत्कटकोटिकः संशयः सः उच्यते। अतः एष संशयः उत्प्रेक्षा वा न्यायादिदृशा समवायेन तिष्ठति आत्मनि, किंतु विषयता संबंधेन अर्थेपि भवति। अतः विषयता संबंधेन अर्थे वर्तमानत्वात् अर्थालंकारः उच्यते। तो उत्प्रेक्षा अर्थालंकारः अस्ति। तो अत्र उत्प्रेक्षा वाच्या एव चमत्कृति हेतु। वाच्या एव उत्प्रेक्षा अत्र वर्तते। क्यं प्रत्ययेन एषा वाच्या अस्ति। क्यं प्रत्ययस्य लोपः नास्ति कृत् प्रत्ययवत्। अतः क्यं प्रत्ययेन वाच्या एव
उत्प्रेक्षा यत्र चमत्कृति हेतु वर्तते। यद्यपि यत्र व्यंग्यार्थः अपि प्रतीयते, यदि हिमगिरेः भुजत्वस्य संभावना भगवत्यां भारत्यां कृता अनेन प्रतीयते यत् भागीरथ्यां श्वैत्यं वर्तते, श्वेतः वर्णः अस्ति। किंच एषा भागीरथी साधारणस्य कस्य जनस्य भुजः नास्ति, अपितु हिमगिरेः वर्तते। हिमगिरेः विशालः, अतः तस्य भुजः अपि विशालः एव। अतः विशालः भुजः यः वर्तते स तनय मैनाक गवेषणाय अत्र जलधि जठरे प्रवेशितः अस्ति। एतेन प्रतीयते मैनाकः समुद्र जठरे पाताले वर्तते। अतः भगवती भागीरथी समुद्रे पातालं यावत् गच्छति, पातालम् अपि चुम्बति। तो भगवत्यां भागीरथ्यां न गंगायां श्वैत्यम् एवं च पातालचुम्बित्वम् दीर्घत्वातिशयः इत्यादयः धर्माः प्रतीयन्ते। कि भगवती भागीरथी श्वेता वर्तते, पाताल चुम्बिनी वर्तते। यतो हि पादाल भुजस्य पाताल चुम्बनं विना मैनाकस्य गवेषणं न संभवति। अतः व्यंग्यार्थः यः वर्तते श्वैत्यादिः, तस्य ज्ञानेनापि कश्चन आनन्दः जायते, चमत्कारः जायते। स चमत्कारः यत्र लेशमात्रं वर्तते। अतः सन्नपि चमत्कारः यः अत्र अस्ति स उत्प्रेक्षा चमत्कृतौ लीनः वर्तते। अत्र उच्यते श्वैत्यपाताल तलचुम्बित्वादीनां भगवत्यां भागीरथ्यां पाताल तलचुम्बित्वं यतस्ति तेषां चमत्कारः लेशतया अंशमात्रेण सन्नपि चमत्कृति वाच्य चमत्कृति जठर उत्प्रेक्षा चमत्कृति जठर निलीनः। उत्प्रेक्षा जन्याजा वर्तते चमत्कृतिः, तस्य एव मध्ये निलीनः अस्ति, प्रविष्टः अस्ति। अर्थात् स चमत्कारः अस्फुटः भवति। अतः उत्प्रेक्षाजन्येन चमत्कारेण स तिरोहितः वर्तते। कथम? यथा काचन ग्रामीणा नारी भवति, तर्हि केसरादीनां विलेपनं संपूर्णे शरीरे तथा करोति येन तस्याः गौरवर्णः आच्छादितः भवति। अंगरागः एव स्फुटतया प्रतीयते। तो ग्रामीण महिला
कृतः यः अंगरागः वर्तते तेन अंगरागेन निगीर्णः यः भवति तस्याः अंगस्य गौरिमा गौरत्वं तद्वदेव चमत्कृति जठरे निलीनः अत्र अस्ति। व्यंग्य चमत्कारः वाच्य चमत्कारस्य मध्ये प्रविष्टः वर्तते अस्फुटः अदृष्टः इव वर्तते। यथा काचित् ग्रामीणा महिला कथम अंगरागः करणीयः, कथम शरीरे केशरादीनां विलेपनं कर्तव्यम् इति न जानाति, अतः लेपनाभावे या सुंदरता तस्याः आसीत् सा तु लेपनेन सुंदरता आच्छादिता भवति। तथैव व्यंग्य चमत्कारे उत्प्रेक्षा वर्तते वाच्या, अतः उत्प्रेक्षा रूपः यः वाच्यार्थः तस्य एव चमत्कारे व्यंग्यजन्यः चमत्कारः प्रविष्टः आच्छादितः अस्ति। तदेव उच्यते उत्प्रेक्षा चमत्कृति जठर निलीना। उत्प्रेक्षायाः या चमत्कृतिः अस्ति, चमत्कारः तस्याः जठरे मध्ये निलीनः प्रविष्टः अस्फुटः आच्छादितः सा प्रतीयते। कथं तन्नागरिकेतर नायिका कल्पित काश्मीर द्रवांगराग निगीर्णः निजांग गौरीमेव। यथा नागरिकेतरा नागरिक नायिका भवति चतुरा, या नगरे बसति सा नायिका चतुरा भवति। किंतु नागरिकेतरा या वर्तते ग्रामीणा नायिका, तया कल्पितः कृतः यः वर्तते काश्मीर द्रवांगरागः, काश्मीर द्रवस्य अंगरागः अंगविलेपनम्, केसर रागस्य अंगविलेपनम् अंगरागः तेन निगीर्णः अस्ति। तेन निगलितः वर्तते या यः निजांग गौरीमा। निज शब्देन अत्र नागरिकेतर नायिकायाः ग्रहणं तस्याः अंगस्य गौरीमा इव गौरत्वम् इव। एवं उत्प्रेक्षाजन्यः अत्र यः चमत्कारः स प्रधानम् अस्ति। अग्रे उच्यते न तादृशोऽस्ति कोऽपि वाच्यार्थो यो मनाग अनामृष्ट प्रतीयमान एव स्वतो रमणीयताम् आधातुं प्रभवति। अस्याः पंक्तेः अर्थः वाच्यः यः अर्थः स तदैव चमत्कारी भवति
यदा स केनचित् व्यङ्ग्यार्थेन सम्बद्धः पोषितः भवति। व्यङ्ग्यार्थ विशिष्टः एव वाच्यार्थः चमत्कारी भवति, न तु व्यङ्ग्यरहितः। ईषदपि यदि वाच्यार्थः व्यङ्ग्यार्थेन विशिष्टः न भवति तर्हि स चमत्कारी न भवति। तन्न तादृशः अस्ति कोऽपि वाच्यार्थः यः मनात् अनामृष्ट प्रतीयमानः, न मृष्टम आमृष्टम प्रतीयमानम मने व्यङ्ग्यम येन सह। अनामृष्ट प्रतीयमानः एव वाच्यार्थः स्वतः रमणीयताम् आधातुं न प्रभवति। अतः अत्र उत्प्रेक्षारूपः यः वाच्यार्थः अस्ति चमत्कारी, तत्र स्वैत्यादि व्यङ्ग्यानामपि योगः अस्ति, किन्तु स्वैत्यादि व्यङ्ग्यानां चमत्कारः यः वर्तते स वाच्यचमत्कारापेक्षया न्यूनः अस्ति। एवं अत्र द्वितीयः यः भेदः वर्तते उत्तम रूपः, तृतीयः यः भेदः अस्ति मध्यम रूपः, तयोः अनयोः काव्यप्रकारयोः एव सर्वं अलंकार प्रधानं काव्यं प्रविशति। यस्मिन् काव्ये अलंकाराणां प्राधान्यं भवति तत्र अर्थालंकाराणां यत्र प्राधान्यं भवति तत्र अर्थालंकारेषु द्विधा स्थिति भवति। केषुचित् अर्थालंकारेषु व्यङ्ग्यार्थः अस्फुटः तथा चमत्कारी न भवति। यथा उपमोत्प्रेक्षादिषु व्यङ्ग्यार्थः अत्र उपमोत्प्रेक्षादिषु अस्फुटः भवति, जागरूकः स न भवति। किन्तु ये अर्थालंकाराः सन्ति यथा समासोक्तिः, अप्रस्तुत प्रशंसा, अपहनुतिः एवं पर्यायोक्तम समासोक्त्यादयः ये अलंकाराः तत्र व्यङ्ग्यार्थः जागरूकः भवति, स्फुटः भवति। तो एवं अलंकारेषु यत्र व्यङ्ग्यार्थः जागरूकः भवति, स्फुटः भवति, तस्य अंतर्भावः मध्यम काव्ये अस्ति। किन्तु यत्र उत्प्रेक्षादिषु अलंकारेषु व्यङ्ग्यार्थः जागरूकः न भवति, अस्फुटः भवति,
तेषाम् उत्प्रेक्षादीनाम् अलङ्काराणाम् अर्थात उत्प्रेक्षाद्यलंकार प्रधानानां काव्यानां तृतीय भेदे अंतर्भावः एवं उपमोत्प्रेक्षादयः अलंकाराः वाच्याः एते अलंकाराः यदा चमत्कारिणः भवन्ति व्यंग्यापेक्षया चमत्कारिणः भवन्ति तदा तत्र तु तृतीय काव्य भेदः स्वीकरणीयः किन्तु समासोक्त्यादिषु यत्र व्यंग्यार्थः स्फुटः भवति तादृशं समासोक्त्याद्यलंकार प्रधानं यत् वर्तते काव्यम् समासोक्त्याद्यलंकार प्रधानं काव्यं द्वितीय भेदे प्रविशति। इत्थं द्वितीये भेदे तृतीये भेदे च वाच्यालंकार प्रधानं काव्यं प्रविष्टं भवति तदेव उच्यते अनयोः एव द्वितीय तृतीय भेदयोः अनयोः एव उत्तम मध्यमयोः द्वितीय तृतीययोः काव्य भेदयोः जागरूका जागरूक गुणीभूत व्यंग्ययोः जागरूकम अजागरूकम च जागरूकम स्फुटम अजागरूकम अस्फुटम गुणीभूतं भवति वाच्यं प्रति उपकारकत्वेन गुणीभूतं भवति व्यंग्यं ययोः तयोः द्वितीय तृतीय भेदयोः एव प्रविष्टं निखिलम् अलंकार प्रधानं काव्यम्। इत्थं द्वितीय काव्य भेदे तृतीय काव्य भेदे च व्यंग्यार्थः वाच्यं प्रति गुणीभूतः यथा अत्रैव उत्प्रेक्षायां स्वैत्यादयः व्यंग्यार्थाः उत्प्रेक्षायाः साधकत्वेन तां प्रति अंगभूताः उत्प्रेक्षा ही संभावना ही सदृशयोः एव क्रियते। हिमगिरि भुजः वर्तते गंगा वर्तते अनयोः सादृश्यं केन धर्मेण यद्वशात् अत्र भागीरथ्यां हिमगिरिभुजत्वस्य संभावना विधीयते। अतः स्वैत्यादयः अत्र अस्फुटाः अजागरूकाः व्यंग्यार्थाः सन्ति ते वाच्यं प्रति गुणीभूताः सन्ति। पूर्वोक्ते उत्तमोत्तम भेदे तु जागरूकाः स्फुटाः चमत्कारिणः ये सन्ति व्यंग्यार्थाः ते व्यंग्यार्थाः वाच्यं प्रति गुणीभूताः भवन्ति। एवं द्वयोरपि काव्यभेदयो व्यंग्यार्थस्य वाच्यसाधकत्वेन वाच्यं प्रति अंगता एव भवति। अतएव उक्तं जागरूका जागरूक गुणीभूत व्यंग्ययोः अनयोः एव द्वितीय तृतीय भेदयोः निखिलं संपूर्णम् अलंकार प्रधानं काव्यं प्रविष्टम्। जागरूकेन व्यंग्येन उपस्कृताः अजागरूकेन व्यंग्येन च उपस्कृताः यावन्तः अर्थालंकाराः सन्ति तत्प्रधानं काव्यं
क्रमेण अनयोः एव भेदयोः प्रविशति इत्थम् तृतीयं काव्यं निरूपितं। काव्यस्य तृतीयः भेदः। चतुर्थः भेदः वर्तते अत्र वाच्यार्थ ज्ञानेन यादृशः चमत्कारः भवति ततोपि अधिकः चमत्कारः भवति शब्दस्वरूप ज्ञानेन। अत्र अर्थजन्या या भवति चमत्कृतिः सा शब्दजन्यां चमत्कृतिं प्रति गुणीभूता भवति, अप्रधानभूता भवति। अतएव उच्यते यत्र यस्मिन् काव्ये अर्थचमत्कृत्युपस्कृता, अर्थस्य चमत्कृत्या चमत्कारेण उपस्कृता, परिपोषिता, अलंकृता शब्द चमत्कृतिः, शब्दस्य चमत्कारः प्रधानं भवति, तत् अधमं तत् काव्यं चतुर्थम् उच्यते। काव्ये क्वचित् शब्दजन्यः चमत्कारः, क्वचन अर्थजन्यः चमत्कारः, अर्थेपि क्वचित् वाच्यार्थजन्यः चमत्कारः, क्वचित् व्यङ्ग्यार्थजन्यः चमत्कारः। एवं व्यङ्ग्यार्थजन्यः चमत्कारः यत्र वाच्यार्थजन्य चमत्कारापेक्षया अपकृष्टः भवति तत्र तु तृतीयम् उक्तम्। किन्तु अर्थचमत्कारापेक्षया यत्र शब्दचमत्कारः प्रधानं भवति, अर्थज्ञानापेक्षया शब्दज्ञाने अधिकः आनन्दः सहृदयानां जायते। अर्थज्ञानेन यादृशः आनन्दः अनुभूयते ततोऽधिकः आनन्दः शब्दज्ञानेन यस्मिन् काव्ये जायते तत्र अर्थ चमत्कृतिः शब्द चमत्कृतेः उपस्कारिका भवति, तां प्रति गुणीभूता भवति, अंगताम् एति इति चतुर्थं काव्यं वर्तते। अस्य उदाहरणं दत्तं। मित्रात्रिपुत्र नेत्राय त्रयी सात्रव सत्रवे गोत्रारी गोत्र जत्राय गोत्रात्रे ते नमो नमः। अत्र कविः कथयति ते तुभ्यं नमो नमः, तुभ्यं भूयो भूयो नमस्कारः। तर्हि कस्मै नमस्कारः? तो तुभ्यं भगवते नमस्कारः। कीदृशाय भगवते? तो मित्रात्रि पुत्र नेत्राय। मित्रः सूर्यः उच्यते। मित्र शब्दः पुल्लिंगे यदा प्रयुज्यते तस्य अर्थः सूर्यः। नपुंसकलिंगे मित्रम् इति यदा प्रयुज्यते तदा स शब्दः सुहृदवाचकः भवति। तो मित्रः और अत्रिपुत्रः, अत्रि नामकः ऋषिः अस्ति, तस्य एव पुत्रः चन्द्रः उच्यते इति पौराणिकी कथा वर्तते। तो मित्रः सूर्यः, अत्रिपुत्रः चन्द्रश्च नेत्रे नयने यस्य तस्मै। तो भगवतः नयनद्वयं यद् वर्तते तत् वामं नयनं चन्द्ररूपं स्वीक्रियते, दक्षिणं नयनं
सूर्य रूपम स्वीक्रियते। अतः सूर्यश्च चंद्रश्च क्रमेण दक्षिणं वामं च नेत्रं यस्य तस्मै भगवते नमः। एवं त्रयी शात्रौ शात्रवे त्रयी वर्तते ऋग अजुः सामरूपाया त्रयी वर्तते वेदः। अतः त्रय्याः वेदस्य ये शात्रवाः सन्ति, शत्रवः ये असुराः वेदद्रोहिणः ये सन्ति, तेषां शत्रुः भगवान् वर्तते। अतः त्रयी शात्रव शत्रवे। त्रय्याः शात्रवाणां शत्रवे भगवान् वेद विरोधिनां शत्रुः अस्ति। एवं गोत्रारी गोत्रजत्राय गो शब्दस्य अर्थः पृथ्वी। तो गाम ये त्रायन्ते ते गोत्राः। गोत्रः यत्र गोत्र शब्दस्य अर्थः पर्वतः। तो गोत्राणां पर्वतानां यह वर्तते अरिः। शत्रुः इन्द्रः। पर्वतानां पक्षाः इन्द्रेण छिन्नाः। अतः पर्वतानां अरिः यह वर्तते इन्द्रः। तो गोत्रारिः इन्द्रः। तस्य गोत्राणि के सन्ति तद्देवाः। गोत्रारेः इन्द्रस्य यत् वर्तते गोत्रं वंशः, तस्मात् गोत्रात् जाताः गोत्रजाः ये सन्ति, इन्द्रवंशजाः ये सन्ति देवाः, तान् गोत्रारी गोत्रजान् यः त्रायते। विविधान् अवतारान् धृत्वा अथवा देवासुर संग्रामे असुरान् अभिभूय देवान् यः रक्षति, तो गोत्राणां पर्वतानां अरेः शत्रोः इन्द्रस्य गोत्रजानां समान वंशजानां देवानां रक्षकाय। और गोत्रात्रे गाम पृथ्वीं यः त्रायते स गोत्राता। यदा रावणादयः आततायिनः जायन्ते तदा पृथ्वी गोरूपं धृत्वा भगवन्तं प्रार्थयते इमान् जहि। एवं पृथिव्याम् असुरान् निहत्य भगवान् धर्मं स्थापयति, पृथिव्याः रक्षां करोति। तद्गां त्रायते इति गोत्राता। त्रयं पालने इति धातो अत्र त्रिच प्रत्ययः। तो गोत्रात्रे ते नमो नमः। तस्मै भगवते नमः यस्य सूर्यश्च चंद्रश्च नेत्रे स्तः। यह भगवान वेद शत्रूणां शत्रुः अस्ति। यह भगवान देवानां रक्षकः पृथिव्याश्च परिपालकः अस्ति। तस्मै नमः। अत्र भगवतः स्तुत्या भगवन्तं प्रति कवेः रतिः भावः व्यज्यते। अतः देवादि विषया रतिः अत्र व्यज्यते। अतः भावः अस्ति, व्यङ्ग्यार्थः अस्ति। एवं अन्येपि व्यङ्ग्यार्थाः सन्ति यत् धर्मरक्षणाय भगवान् सदा उद्यतः इत्यपि व्यङ्ग्यार्थः प्रतीयते। तो व्यङ्ग्यार्थस्तु अस्ति, किन्तु तस्य अत्र चमत्कृतौ किमपि योगदानं नास्ति। किन्तु वाच्यार्थः यः वर्तते भगवान् रूपः सोऽत्र
तथा चमत्कारी नास्ति यथा मित्रात्रि पुत्र नेत्राय इत्यत्र त्र इति वर्णानाम आवृत्त्या यह वृत्त्यनुप्रासः यत्र वर्तते तो अनुप्रासालंकारस्यैव शब्दालंकारस्यैव अत्र चमत्कारिता वर्तते। प्रतीयते यत् कवेः भगवन्तं प्रति तथा भक्तिः नास्ति अथवा भगवतः एतादृशस्य स्वभावस्य प्रतिपादने तात्पर्यं नास्ति, वस्तुतः तस्य अनुप्रासस्यैव निबंधने तात्पर्यं वर्तते। तो कवि तात्पर्य विषयता मुख्य रूपेण शब्दालंकारे एव अस्ति। अतः अत्र अर्थः सन्नपि अर्थस्य चमत्कृतिस्तु भवत्येव। भगवद्रूपस्य अर्थस्य ज्ञानेन आनन्दः कश्चन भवत्येव, आनन्दः जायते, किन्तु अर्थ चमत्कृत्यपेक्षया शब्द चमत्कृति एव प्रधानभूता। अतः शब्द चमत्कृत्या अर्थ चमत्कृति अत्र अभिभूता वर्तते। अग्रे उच्यते अत्र अर्थ चमत्कृति शब्द चमत्कृतौ लीना वर्तते, प्रविष्टा वर्तते। शब्द चमत्कृतेः पृथक रूपेण अर्थ चमत्कृति अत्र तथा नानुभूयते। इत्थं रसगंगाधरे काव्यस्य चत्वारः भेदाः प्रतिपादिताः। उत्तमोत्तमम्, उत्तमं, मध्यमम्, अधमं च। अतः मध्यमाधम काव्ययोः अधम मध्यम काव्ययोः विषये अत्र ग्रंथे यदुक्तं तद्विचारितं। पुनः अग्रिमः ग्रन्थः सोमवासरतः भविष्यति।